सर्वेभ्यः शुभोदयं। मम नाम सी.पी. शास्त्री। रक्षितः पक्षिसेवकः इति नाम्ना एकां कथां श्रावयामि, कृपया शृण्वन्तु। एकदा किञ्चन कार्यं निमित्तीकृत्य स्कूटर् यानेन विपणिं गत्वा प्रत्यागमनसमये अहम् इतस्ततः क्रीडन्तं बालकं दृष्टवान्। बालकः उद्धतः एव तु न दृष्टः। समीपं गतः अहं तस्य हस्ते सूत्रबद्धं पक्षिसेवकं दृष्टवान्। सः बालकः तदा तदा पक्षिणं विमुञ्चति स्म। यदा पक्षी उड्डयते तदा सूत्रम् अधः आकृष्य तं सेवकं हस्तेन गृह्णाति स्म। इत्थं पुनः पुनः क्रीडन्तं बालकं दृष्ट्वा व्याकुलतया आकलितः अहं झटिति स्कूटर्यानं मार्गपार्श्वे निधाय बालकं गृहीतुम् उद्युक्तः अभवम्। मां दृष्ट्वा बालकः भयात् पक्षिणं त्यक्त्वा धावितवान्। पक्षी उड्डीय समीपस्थं वृक्षम् आरुह्य अतिष्ठत्। मया समीपस्थवृक्षात् लम्बमानं सूत्रं दृष्टम्। अहं विना रवं मन्दं मन्दं वृक्षस्य समीपं गत्वा लम्बमानं श्वेतवर्णसूत्रं गृहीत्वा पक्षिणम् अधः आकृष्य हस्तेन गृहीत्वा सक्षेमं गृहं नीतवान्। किञ्चित् कालानन्तरं मया पक्षिसूत्रमुक्तः कृतः। पक्षिणं परीक्ष्य उष्णजलेन तदीयपादौ प्रक्षाल्य मया व्रणितप्रदेशः हरिद्राचूर्णेन लिप्तः। तथापि व्रणितः सः पक्षी शक्तिहीनताकारणतः मम हस्ते एव अचेतनस्थितौ अतिष्ठत्। उच्छ्वासनिश्वासाभ्यां मया अवगतं यत् पक्षी सजीवः अस्ति इति। अहं सन्तुष्टः अभवम्। सत्वरं श्रान्तिनिवारणं भवेदिति मत्वा होमियोपतीयस्य आर्निकामाण्ट् 200 इत्येतस्य औषधस्य 4-5 मधुरगोलिकाः चूर्णीकृत्य पक्षिणः मुखम् उद्घाट्य मया अन्तः स्थापिताः। अहो आश्चर्यं! तदौषधं मन्दतया खादितं तेन। पश्चात् पाकशालातः रन्ध्रयुक्तकण्डोलम् आनीय तस्मिन् तोलं प्रसार्य मया सः शायितः। एकहोरानन्तरं निद्रातः उत्थितः पक्षी उड्डयनं कर्तुं पुनः पुनः पक्षयोः चालनम् अकरोत्। अहं झटिति कण्डोलतः तं बहिः नीत्वा गृहस्य पृष्ठभागे वृक्षस्य समीपे पिहितहस्तम् उद्घाटितवान्। सकृत् पक्षी किलकिलारवेण धन्यवादं प्रकटय्य स्वनीडं प्रति गतवान्। ततः जातम् आनन्दं किमिति अहं वर्णयेयम्। धन्यवादाः। जयतु संस्कृतं, जयतु भारतं। शुभं भूयात्।